देव ब्राह्मणाग्नि सन्निभ्य श्री राम भगवान देवस्य जन्म वार्षिक उत्सव कर्म समये चतुर्थाङ्कृत देवतानायितः वार्षिक उत्सव कर्म समये सप्तभूतं देवतानां कायिक जायिक वाचिक मानसिक सांसारिक महापातक पूर्वपातक षोडपातक एकाहिक द्वाहिक त्राहिक अर्धजामिक मुहूर्तिक वातो कफपित नानादि रोग पदार्थ पूर्वकं जे जे ग्रह सन्तं ते सह शान्तार्थे जे जे ग्रह शान्तं ते सह प्रीत्यर्थे विश्वर कल्याणार्थे समस्त भक्तमानଙ୍କର ସର୍ବାର୍ଥ ଶାନ୍ତି ପୂର୍ବକ ହୋମ କର୍ମ କରିଛେ। ସଂକଳ୍ପ କୁର୍ବି ହୋ ସବୁ ଢାଳି ସଂକଳ୍ପ କୁର୍ବି ହୋ। ପାତ୍ରୀ ଉଲ୍ଟେଇ ଦିଅ ସେ କୁଆଡ଼େ କଣ। अस्मिन् असङ्कल्पिते कर्मणि सिद्धिरस्तु। जावन्तो भयः शिव सङ्कल्पमस्तु। शुभं भवतु, शुभं भवतु, शुभं भवतु। ॐ सदा बृहस्पतिः ख्यातमुच्यते। ओमांश राधेयं सुपरिचराः पुरुषार्थं पुरुषपरुः। ॐ स्वतोमिङ्गे तर्पय, ॐ चक्षुमिङ्गे तर्पय, ॐ नासिके ओमिङ्गे तर्पय, ॐ हृदयेङ्गे तर्पय। ब्राह्मणानवयतेभ्य नमः। ॐ जजाग्रतो दुरमदेति दैवं तदाङ्गसुप्तस्य तथैव दुर्गं ज्योतिषा ज्योतिरेकः तन्मे मनः शिवसङ्कल्पमस्तु। अचानक ए घियो काहीँ तल कि स्टार्ट होला भयो। बसो पवित्रवसी सहस्रधारं देवस्त्वां देवस्त्वां सवितानार्भवन्तय पश्यो पवित्रेण शतधारं सुप्रभागमत्। ସମସ୍ତଙ୍କ ଉପରେ କରନି, ଏକା ଉପରେ କର ଗୋଟେ ଜାଗାରେ। आय नमः, ॐ पद्माय नमः, ॐ प्रकृतिव्रतेभ्यो नमः, ॐ विकारमय्य नमः, ॐ केशरेभ्यो नमः, पञ्चशतविनाभ्यो नमः, ॐ सममण्डलाय नमः, ॐ वह्निमण्डलाय नमः।